श्री गुरुभ्यो नमः परमगुरुभ्यो नमः श्रीमदानंदतीर्थ भगवत्पादाचार्य गुरुभ्यो नमः हरि ओम लक्षावर्ति हरिवायुस्तुति मंत्रपारायण समिति ರಾಘವೇಂದ್ರ ಗುರು ರಾಘವೇಂದ್ರ ಆರಾಧನದ ಪ್ರಯುಕ್ತವಾಗಿ 4 ವಾರ ಕಾಲಗಳಲ್ಲಿ ಈ 12 ದಿವಸಗಳಲ್ಲಿ ನಾವು ಗುರು ರಾಘವೇಂದ್ರರ ಗ್ರಂಥಮಾಲಾ ಎಂಬುದಾಗಿ ರಾಯರು ಮಾಡಿಕೊಟ್ಟಿರುವ 5 ಗ್ರಂಥಗಳನ್ನು ಪಾಠ ಮಾಡಬೇಕು ಅಂತ ಸಂಕಲ್ಪ ಮಾಡಿ ನಾವು 4 ಗ್ರಂಥಗಳನ್ನು ನೋಡಿದ್ದೆವು. ಪ್ರಾತ ಸಂಕಲ್ಪ ಗದ್ಯ, ಸರ್ವಸಮರ್ಪಣ ಗದ್ಯ, ನದೀತಾರತಮ್ಯ ಸ್ತೋತ್ರ ಮತ್ತು ರಾಮಚಾರಿತ್ರ ಮಂಜರಿ 4 ವಾರ ಕಾಲಗಳಲ್ಲಿ ನಾವು ನೋಡಿದ್ದೆವು. ಈ ವಾರ ಇವತ್ತಿಂದ ಪ್ರಾರಂಭ ಮಾಡಿ ನಾವು ರಾಯರು ಮಾಡಿರುವಂತಹ ಕೃಷ್ಣ ಚಾರಿತ್ರ ಮಂಜರಿ ಎಂಬ ಗ್ರಂಥವನ್ನ ನೋಡೋಣ. ಪಾಠ ಶುರುವಾಗುತ್ತೆ. ನಮ್ಮ ಜೊತೆಯಾಗಿ ಅವರು ವೈಭವ್ ಕೃಷ್ಣ ಇದ್ದಾರೆ. ಅವರು ಮತ್ತು ರಿಪೀಟ್ ಮಾಡ್ತಾರೆ. ಅದೇ ರೀತಿಯಲ್ಲಿ ನೀವು ಮತ್ತು ಫಾಲೋ ಮಾಡಬೇಕು ಅಂತ ಕೇಳಿದ್ದೆ. अतः श्री राघवेन्द्रयति विरचित कृष्ण चारित्र मंजरी विष्णुर्ब्रह्मादिदेवैः क्षितिभरहरणः प्रार्थितः प्रादुरासीत् विष्णुर्ब्रह्मादिदेवैः क्षितिभरहरणे प्रार्थितः प्रादुरासीत् विष्णुर्ब्रह्मादिदेवैः क्षितिभरहरणे प्रार्थितः प्रादुरासीत् विष्णुर्ब्रह्मादिदेवैः क्षितिभरहरणे प्रार्थितः प्रादुरासीत् देवक्यां नन्दनन्दी शिशुवधविहितां पूतनां यो जघान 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 विष्णुर्ब्रह्मादिदेवैः क्षितिभरहरणे प्रार्थितः प्रादुरासीत् देवक्यां नन्दनन्दी शिशुवधविहितां पूतनां यो जघान
विष्णुर्ब्रह्मादिदेवैः क्षितिभरहरणे प्रार्थितः प्रादुरासीत् देवक्यां नन्दनन्दी शिशुवदविहितां पूतनां यो जघान विष्णुर्ब्रह्मादिदेवैः क्षितिभरहरणे प्रार्थितः प्रादुरासीत् देवक्यां नन्दनन्दी शिशुवदविहितां पूतनां यो जगान उत्थानौत्सुक्यकाले उत्थानौत्सुक्यकाले रथचरणगतं चासुरं पादघातैः उत्थानौत्सुक्यकाले रथचरणगतं चासुरं पादघातैः उत्थानौत्सुक्यकाले रथचरणगतं चासुरं पादघातैः उत्थानौत्सुक्यकाले रथचरणगतं चासुरं पादघातैः चक्रावर्तं च मात्रा गुरुरिति निहितः भूतले सोवतान्माम् चक्रावर्तं च मात्रा गुरुरिति निहितो भूतले सोवतान्माम् चक्रावर्तं च मात्रा गुरुरिति निहितो भूतले सोवतान्माम् चक्रावर्तं च मात्रा गुरुरिति निहितो भूतले सोवतान्माम् उत्थानौत्सुक्यकाले रथचरणगतं चासुरं पादघातैः चक्रावर्तं च मात्रा गुरुरिति निहितो भूतले सोवतान्माम् उत्थानौत्सुक्यकाले रथचरणगतं चासुरं पादघातैः चक्रावर्तं च मात्रा गुरुरिति निहितो भूतले सोवतान्माम् उत्थानौत्सुक्यकाले रथचरणगतं चासुरं पादघातैः
चक्रावर्तं च मात्रा गुरुरिति निहितो भूतले सोऽवतान्माम् विष्णुर्ब्रह्मादिदेवैः क्षितिभरहरणे प्रार्थितप्रादुरासीत् देवक्यां नन्दनन्दी शिशुवधविहितां पूतनां योज औत्सुक्यकाले रथचरणगतं चासुरं पादघातैः चक्रावर्तं च मात्रा गुरुरिति निहितो भूतले सोऽवतान्माम् विष्णुर्ब्रह्मादिदेवैः क्षितिभरहरणे प्रार्थितप्रादुरासीत् देवक्यां नन्दनन्दी शिशुवधविहितां पूतनां यो जघान उत्तानौत्सुक्यकाले रथचरणगतं चासुरं पादघातैः चक्रावर्तं च मात्रा गुरुरिति निहितो भूतले सोऽवतान्माम् ನಾವು ಸ್ಪ್ಲಿಟ್ ಮಾಡಿ ಎಲ್ಲ ವೇಳೆ ಕ್ಷಿತಿಭರ ಹರಣಃ ಸೇರಿಸಿ ಎಲ್ಲ ವೇಳೆ ಕ್ಷಿತಿಭರ ಹರಣೆ ಹಂಗಂತ ಬರಬೇಕು ಅದರಿಂದ ಯೋ ಮಾತುರ್ಜೃಂಭಮಾನಃ यो मातुर्जृंभमानः यो मातुर्जृंभमानः जगदिदमखिलम् जगदिदमखिलम् दर्शयन्नङ्गरूढो यो माथुर्जृंभमाणो जगदिदमखिलम् दर्शयन्नङ्गरूढो यो मातुर्जृंभमाणो जगदिदमखिलम् दर्शयन्नङ्गरूढो यो मातुर्जृंभमाणो जगदिदमखिलम् दर्शयन्नङ्गरूढो गर्गेणाचीर्णनामा कृतरुचिरमहाभाललीलो वयस्यैः गर्गेणाचीर्णनामा गर्गेणाचीर्णनामा कृतरुचिरमहाभाललीलो वयस्यैः कृतरुचिरमहाभाललीलो वयस्यैः कृतरुचिरमहाभाललीलो वयस्यैः यो माथुर्जृंभमाणो जगदिदमखिलम् दर्शयन्नङ्गरूढो
गर्गेनाचीर्णनामा कृतरुचिरमहाबाललीलो वयस्यैः यो मातुर्जृम्भमाणो जगदिदमखिलं दर्शयन्नङ्गरूढो गर्गेणाचीर्णनामा कृतरुचिरमहाबाललीलो वयस्यैः यो मातुर्जृम्भमाणो जगदिदमखिलं दर्शयन्नङ्गरूढो गर्गेणाचीर्णनामा कृतरुचिरमहाबाललीलो वयस्यैः गोपीगेहेषु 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 भाण्डस्थितमुरुदयया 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 क्षीरदध्यादिमुष्णन् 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 मृन्नाभक्षीति मातुः मृन्नाभक्षीति मातुः मृन्नाभक्षीति मातुः स्ववधनगजगद् स्ववदनगजगद् स्ववदनगजगद् भासयन् भासतां मे भासयन् भासतां मे भासयन् भासतां मे गोपीगेहेषु भाण्डस्थितमुरुदयया क्षीरदध्यादिमुष्णन् गोपीगेहेषु भाण्डस्थितमुरुदयया क्षीरदध्यादिमुष्णन् गोपीगेहेषु भाण्डस्थितमुरुदयया क्षीरदध्यादिमुष्णन् मृन्नाभक्षीति मातुः स्ववधनगजगद् भासयन् भासतां मे मृन्नाभक्षीति मातुः स्ववदनगजगद् भासयन् भासतां मे मृन्नाभक्षीति मातुः स्ववदनगजगद् भासयन् भासतां मे गोपीगेहेषु भाण्डस्थितमुरुदयया क्षीरदध्यादिमुष्णन् मृन्नाभक्षीति मातुः स्ववदनगजगद् भासयन् भासतां मे गोपीगेहेषु भाण्डस्थितमुरुदयया क्षीरदध्यादिमुष्णन् मृन्नाभक्षीति मातुः स्ववदनगजगद् भासयन् भासतां मे गोपीगेहेषु भाण्डस्थितमुरुदयया
क्षीरदध्यादिमुष्णन् मृन्नाभक्षीति मातुः स्ववदनगजगद्भासयन् भासतां मे दद्नो मत्रस्य भङ्गाद् दध्नो मत्रस्य भङ्गाद् दध्नो मत्रस्य भङ्गाद् उपगमितरुषा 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 नन्दपत्न्याथ बद्धः नन्दपत्न्यात बद्धः नन्दपत्न्यात बद्धः दद्नो मत्रस्य भङ्गादुपगमितरुषा नन्दपत्न्याथ बद्धः दध्नो मत्रस्य भङ्गादुपगमितरुषा नन्दपत्न्याथ बद्धः दध्नो मत्रस्य भङ्गादुपगमितरुषा नन्दपत्न्यात बद्धः कृच्छ्रेणो लूखलेयः कृच्छ्रेणो लूकलेयः कृच्छ्रेणो लूकलेयः धनपतितनयः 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 मोचयामास शापात् मोचयामास शापात् मोचयामास शापात् कृच्छ्रेणो लूखलेयो धनपतितनयौ मोचयामास शापात् कृच्छ्रेणो लूकलेयो धनपतितनयौ मोचयामास शापात् कृच्छ्रेणो लूकलेयो धनपतितनयौ मोचयामास शापात् दद्नो मत्रस्य भङ्गादुपगमितरुषा नन्दपत्न्याथ बद्धः कृच्छ्रेणो लूखलेयो धनपतितनयौ मोचयामास शापात् दध्नो मत्रस्य भङ्गादुपगमितरुचा शानन्दपत्न्यात बद्धः कृच्छ्रेणो लूकलेयो धनपतितनयौ मोचयामास शापात् दध्नो मत्रस्य भङ्गादुपगमितरुषा नन्दपत्न्यात बद्धः कृच्छ्रेणो लूकलेयो धनपतितनयौ मोचयामास शापात् नन्दाद्यैः प्राप्य बृन्दावनमिह रमयन्
प्राप्य वृन्दा वनमिह रमयन् प्राप्य वृन्दावनमिह रमयन् प्राप्य वृन्दावनमिह रमयन् वेणुनादाधिभिर्यो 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 वत्सान् पान्वत्सरूपम् वत्सान् पान्वत्सरूपम् वत्सान् पान्वत्सरूपम् क्रतुभुघरिमथो क्रतुभुगरिमतो क्रतुभुगरिमतो पोथयन् सोवतान्माम् पोतयन् सोवतान्माम् पोतयन् सोवतान्माम् नन्दाध्यै प्राप्य वृन्दावनमिह रमयन् वेणुनादाधिभिर्यः नन्दाद्यै प्राप्य वृन्दावनमिह रमयन् वेणुनादादिभिर्यः नन्दाद्यै प्राप्य वृन्दावनमिह रमयन् वेणुनादादिभिर्यः वत्सान् पान्वत्सरूपम् क्रतुभुघरिमथो पोथयन् सोवतान्माम् वत्सान् पान्वत्सरूपम् क्रतुभुगरिमतो पोतयन् सोवतान्माम् वत्सान् पान्वत्सरूपम् क्रतुभुगरिमतो पोतयन् सोवतान्माम् नन्दाध्यै प्राप्य वृन्दावनमिह रमयन् वेणुनादाधिभिर्यो वत्सान् पान्वत्सरूपम् क्रतुभुघरिमथो पोथयन् सोवतान्माम् नन्दाद्यै प्राप्य वृन्दावनमिह रमयन् वेणुनादादिभिर्यो वत्सान् पान्वत्सरूपम् क्रतुभुगरिमतो पोतयन् सोवतान्माम् नन्दाद्यै प्राप्य वृन्दावनमिह रमयन् वेणुनादादिभिर्यो वत्सान् पान्वत्सरूपम् क्रतुभुगरिमतो पोतयन् सोवतान्माम् रक्षन् वत्सां वयस्यैः रक्षन् वत्सान् वयस्यैः रक्षन् वत्सान् वयस्यैः भगमभिनदतो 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 तिग्मतुण्डे गृहीत्वा तिग्मतुण्डे गृहीत्वा तिग्मतुण्डे गृहीत्वा रक्षन् वत्सां वयस्यैः
वयस्यैः बघमभिनधतो दिग्मतुण्डे गृहीत्वा रक्षन् वत्सान् वयस्यैः भगमभिनधतो दिग्मतुण्डो गृहीत्वा रक्षन् वत्सान् वयस्यैः भगमभिनधतो दिग्मतुण्डे गृहीत्वा प्रीतिं कर्तुं सखीनाम् प्रीतिं कर्तुं सखीनाम् प्रीतिं कर्तुं सखीनाम् करमपि बलतः करमपि बलतः घातयन् कालियाहिं प्रीतिं कर्तुं सखीनां करमपि बलतो घातयन् कालियाहिं प्रीतिं कर्तुं सखीनां करमपि बलतो घातयन् कालियाहिं प्रीतिं कर्तुं सखीनां करमपि बलतो घातयन् कालियाहिं रक्षन् वत्सान् वयस्यैः भगमभिनदतो दिग्मतुण्डे गृहीत्वा प्रीतिं कर्तुं सखीनां खरमपि बलतो घातयन् कालियाहिम् रक्षन् वत्सान् वयस्यैः भगमभिनदतो दिग्मतुण्डे गृहीत्वा प्रीतिं कर्तुं सखीनां करमपि बलतो घातयन् कालियाहिम् रक्षन् वत्सान् वयस्यैः भगमभिनदतो दिग्मतुण्डे गृहीत्वा प्रीतिं कर्तुं सखीनां करमपि बलतो घातयन् कालियाहिम् उन्मत्योद्वास्य कृष्णामतिविमलजलाम् यो व्यधाद्धाववह्निं वह्निं यो व्यधाद्धाववह्निं यो व्यधाद्धाववह्निम् उन्मत्योद्वास्य कृष्णामतिविमलजलाम्
यो व्यधाद्धाववह्निम् उन्मत्योद्ध्वास्य कृष्णामतिविमलजलां यो व्यधाद्धाववह्निम् उन्मत्योद्ध्वास्य कृष्णामतिविमलजलां यो व्यधाद्धाववह्निम् सुप्तानावृत्य गोष्ठः गुप्तानावृत्य गोष्ठः सुप्तानावृत्य गोष्ठः स्थितमपि पदसौ स्थितमपि बधसौ स्थितमपि बधसौ दुष्टवृक्षच्छिदव्यात् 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 सुप्तानावृत्य गोष्ठे स्थितमपि पदसौ दुष्टवृक्षच्छिदव्यात् सुप्तानावृत्य गोष्ठे स्थितमपि बधसौ दुष्टवृक्षच्छिदव्यात् सुप्तानावृत्य गोष्ठे स्थितमपि बधसौ दुष्टवृक्षच्छिदव्यात् उन्मत्योद्ध्वास्य कृष्णामतिविमलजलां यो व्यधाद्धाववह्निम् सुप्तानावृत्य गोष्ठे स्थितमपि बधसौ दुष्टवृक्षच्छिदव्यात् उन्मत्योद्ध्वास्य कृष्णामतिविमलजलां यो व्यधाद्धाववह्निम् सुप्तानावृत्य गोष्ठे स्थितमपि बधसौ दुष्टवृक्षच्छिदव्यात् उन्मत्योद्ध्वास्य कृष्णामतिविमलजलां यो व्यधाद्धाववह्निम् सुप्तानावृत्य गोष्ठे स्थितमपि बधसौ दुष्टवृक्षच्छिदव्यात् दुर्गारण्यप्रवेशाच्युत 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 निजसरणीम् निजसरणीं गोगणाह्वयध्यो गोहनानाह्वयद्यः गोगणानाह्वयद्यः गोगणानाह्वयद्यः धावाग्निं तत्र पीत्वा दावाग्निं तत्र पीत्वा दावाग्निं तत्र पीत्वा समपुषधनुगान्
समपूषधनुगान् गोपकाना विशन्नान् गोपकानाविशन्नान् गोपकानाविशन्नान् दुर्गारण्यप्रवेशाच्युत निजसरणीन् गोहनानाह्वयद्यः दुर्गारण्यप्रवेशाच्युतनिजसरणीन् गोगणानाह्वयद्यः दुर्गारण्यप्रवेशाच्युतनिजसरणीन् गोगणानाह्वयद्यः धावाग्निं तत्र पीत्वा समपुषधनुगान् गोपकाणाविशन्नान् दावाग्निं तत्र पीत्वा समपुषधनुगान् गोपकानाविशन्नान् दावाग्निं तत्र पीत्वा समपुषधनुगान् गोपकानाविशन्नान् दुर्गारण्यप्रवेशाच्युत निजसरणीन् गोगणानाह्वयद्यो धावाग्निं तत्र पीत्वा समपुषधनुगान् गोपकाणाविशन्नान् दुर्गारण्यप्रवेशाच्युतनिजसरणीन् गोगणानाह्वयद्यो दावाग्निं तत्र पीत्वा समपुषधनुगान् गोपकानाविशन्नान् दुर्गारण्यप्रवेशाच्युतनिजसरणीन् गोगणानाह्वयद्यो दावाग्निं तत्र पीत्वा समपुषधनुगान् गोपकानाविशन्नान् गोभिर्गोपैः परीतः गोभिर्गोपैः परीतः गोभिर्गोपैः परीतः हरिदुदकतटस्थोपलः हरिदुदकतटस्थोपले भोज्यमन्नम् सरिदुदकतटस्थोपले भोजमन्नम् सरिदुदकतटस्थोपले भोज्यमन्नम् भुक्त्वा वेणोर्निनादाद् भुक्त्वा वेणोर्निनादात् भुक्त्वा वेणोर्निनादात् व्रजगतवनिता चित्तहारी व्रजगतवनिता चित्तहारी व्रजगतवनिता चित्तहारी समाव्यात् समाव्यात् समाव्यात्
गोभिर्गोपैः परितः सरिदुदकतटस्थोफले भोज्यमन्नम् गोभिर्गोपैः परितः सरिदुदगतटस्थोपले भोज्यमन्नम् गोभिर्गोपैः परितः सरिदुदगतटस्थोपले भोज्यमन्नम् भुक्त्वा वेणोर्निनादाद् व्रजगतवनिता चित्तहारी समाव्यात् भुक्त्वा वेणोर्निनादात् व्रजगतवनिता चित्तहारी समाव्यात् भुक्त्वा वेणोर्निनादात् व्रजगतवनिता चित्तहारी समाव्यात् गोभिर्गोपैः परितः सरिदुदकतटस्थोपले भोज्यमन्नम् भुक्त्वा वेणोर्निनादाद् व्रजगतवनिता चित्तहारी समाव्यात् गोभिर्गोपैः परितः सरिदुदगतटस्थोपले भोज्यमन्नम् भुक्त्वा वेणोर्निनादात् व्रजगतवनिता चित्तहारी समाव्यात् गोभिर्गोपैः परितः सरिदुदगतटस्थोपले भोज्यमन्नम् भुक्त्वा वेणोर्निनादात् व्रजगतवनिता चित्तहारी समाव्यात् कृष्णोऽस्माकं पतिः स्यात् कृष्णोऽस्माकं पतिः स्यात् कृष्णोऽस्माकं पतिः स्यात् इति कृततपसाम् इति कृततपसाम् मज्जने गोपिकाणाम् मज्जने गोपिकाणाम् कृष्णोऽस्माकं पतिः स्यात् इति कृततपसाम् मज्जने गोपिकाणाम् कृष्णोऽस्माकं पतिः स्यात् इति कृततपसां मज्जने गोपिकाणाम् कृष्णोऽस्माकं पतिः स्यात् इति कृततपसां मज्जने गोपिकाणाम् नग्नानां वस्त्रधाता नग्नानां वस्त्रधाता नग्नानां वस्त्रधाता द्विजवरवनिता द्विजवरवनिता नीतमन्नं समश्नन् नीतमन्नं समश्नन्
नीतमन्नं समश्नन् नग्नानां वस्त्रधाता द्विजवरवनिता नीतमन्नं समश्नन् नग्नानां वस्त्रधाता द्विजवरवनिता नीतमन्नं समश्नन् नग्नानां वस्त्रधाता द्विजवरवनिता नीतमन्नं समश्नन् कृष्णोऽस्माकं पतिः स्यात् इति कृततपसां मज्जने गोपिकाणां नग्नानां वस्त्रधाता द्विजवरवनिता नीतमन्नं समश्नन् कृष्णोऽस्माकं पतिः स्यात् इति कृततपसां मज्जने गोपिकाणां नग्नानां वस्त्रधाता द्विजवरवनिता नीतमन्नं समश्नन् कृष्णोऽस्माकं पतिः स्यात् इति कृततपसां मज्जने गोपिकाणां नग्नानां वस्त्रदाता द्विजवरवनिता नीतमन्नं समश्नन् श्रान्तैर्गोपैः समं यः श्रान्तैर्गोपैः समं यः श्रान्तैर्गोपैः समं यः भलमथन भलावाहृतेऽस्मिन् बलमतन बलावाहृतेऽस्मिन् बलमतन बलावाहृतेऽस्मिन् सवृष्टौ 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 प्रोद्धृत्याहार्यवर्यम् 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 निजजनमखिलम् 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 पालयन् पात्वसौ माम् पालयन् पात्वसौ माम् पालयन् पात्वसौ माम् श्रान्तैर्गोपैः समं यो भलमथन भलावाहृतेऽस्मिन् सवृष्टौ श्रान्तैर्गोपैः समं यो भलमतन भलावाहृतेऽस्मिन् सवृष्टौ श्रान्तैर्गोपैः समं यो भलमतन भलावाहृतेऽस्मिन् सवृष्टौ प्रोद्धृत्याहार्यवर्यम् निजजनमखिलम् पालयन् पात्वसौ माम् प्रोद्धृत्याहार्यवर्यम् निजजनमखिलम् पालयन् पात्वसौ माम् प्रोद्धृत्याहार्यवर्यम्
प्रोद्धृत्याहार्यवर्यं निजजानमखिलं पालयन् पात्वसौ माम् श्रान्तैर्गोपैः समं यो भलमथन भलावाहृतेऽस्मिन् सवृष्टौ प्रोद्धृत्याहार्यवर्यं निजजनमखिलं पालयन् पात्वसौ माम् श्रान्तैर्गोपैः समं यो फलमतन बलावाहृतेऽस्मिन् सवृष्टौ प्रोद्धृत्याहार्यवर्यं निजजनमखिलं पालयन् पात्वसौ माम् श्रान्तैर्गोपैः समं यो बलमतर बलावाहृतेऽस्मिन् सवृष्टौ प्रोद्धृत्याहार्यवर्यं निजजनमखिलं पालयन् पात्वसौ माम् ಒಂದು ಶ್ಲೋಕ ನೋಡೋಣ. ನಾವು 5 ನಿಮಿಷ ಲೇಟ್ ಆಗಿ ಶುರು ಮಾಡಿದ್ದೇವೆ. ಗೋವಿಂದಾಖ್ಯೋತಾಥಂ गोविन्दाख्योततातं गोविन्दाख्योततातं जलपतिहृतमानीय लोकं स्वकीयं जलपतिहृतमानीय लोकं स्वकीयं जलपतिहृतमानीय लोकं स्वकीयं गोविन्दाख्योतताथं जलपतिहृतमानीय लोकं स्वकीयं गोविन्दाख्योततातं जलपतिहृतमानीय लोकं स्वकीयं गोविन्दाख्योततातं जलपतिहृतमानीय लोकं स्वकीयं नन्दादीनां प्रदर्श्य नन्दादीनां प्रदर्श्य नन्दादीनां प्रदर्श्य व्रजगतवनिताः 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 गानकृष्टार्थचित्ताः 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 नन्दादीनां प्रदर्श्य व्रजगतवनिताः गानकृष्टार्थचित्ताः नन्दादीनां प्रदर्श्य व्रजगतवनिताः गानकृष्टार्थचित्ताः नन्दादीनां प्रदर्श्य व्रजगतवनिताः गानकृष्टार्थचित्ताः गोविन्दाख्योतताथं जलपतिहृतमानीय लोकं स्वकीयं नन्दादीनां प्रदर्श्य व्रजगतवनिताः
गानकृष्टार्थचित्ताः गोविन्दाच्योततातं जलपतिहृतमानीयलोकं स्वकीयम् नन्दादीनां प्रदर्श्य व्रजगतवनिताः गानकृष्टार्थचित्ताः गोविन्दाच्योततातं जलपतिहृतमानीयलोकं स्वकीयम् नन्दादीनां प्रदर्श्य व्रजगतवनिताः गानकृष्टार्थचित्ताः यक्कालिन्द्यां निशायामरमयतमलज्योत्स्नया निशायामरमयधमलज्योत्स्नया निशायामरमयधमलज्योत्स्नया दीपितायां यक्कालिन्द्यां निशायामरमयदमलज्योत्स्नया दीपितायां यक्कालिन्द्यां निशायामरमयधमलज्योत्स्नया दीपितायां यक्कालिन्द्यां निशायामरमयधमलज्योत्स्नया दीपितायाम् सार्वङ्खीर्नर्मवाक्यैः सार्वङ्गीर्नर्मवाक्यैः सार्वङ्गीर्नर्मवाक्यैः स्तनभरणमिताः स्तनभरणमिताः प्रीणयन् प्रीयतान्नः प्रीणयन् प्रीयतान्नः प्रीणयन् प्रीयतान्नः सार्वङ्घीर्नर्मवाक्यैः स्तनभरणमिताः प्रीणयन् प्रीयतान्नः सार्वङ्गीर्नर्मवाक्यैः स्तनभरणमिताः प्रीणयन् प्रीयतान्नः सार्वङ्गीर्नर्मवाक्यैः स्तनभरणमिताः प्रीणयन् प्रीयतान्नः यक्कालिन्द्यां निशायामरमयदमलज्योत्स्नया दीपितायां सार्वङ्घीर्नर्मवाक्यैस्तनभरणमिताः प्रीणयन् प्रीयतान्नः यक्कालिन्द्यां निशायामरमयधमलज्योत्स्नया दीपितायां सार्वङ्गीर्नर्मवाक्यैस्तनभरणमिताः प्रीणयन् प्रीयतान्नः यक्कालिन्द्यां निशायामरमयधमलज्योत्स्नया
ज्योत्स्नया दीपितायां सार्वङ्गीर्नर्मवाक्यैस्तनभरणमिताः प्रीणयन् प्रीयतान्नः